ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। ओम शंकरं शंकराचार्यं केशवं वादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। द्वितीयः श्लोकः। संगः सत्सु विधीयतां भगवतो भक्तिर्दृढा धीयताम् शान्त्यादिः परिचीयतां दृढतरं कर्माशु संत्यज्यताम् सद्विद्वानुपसृप्यतां प्रतिदिनं तत्पादुका सेव्यताम् ब्रह्मैकाक्षरमर्थ्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम्। गत कक्षायां वयं द्वादशतमं साधनं अथवा द्वादशतमया साधना अस्ति तस्मिन् विषये विचारं कुर्वन्तः आस्म। तत्र इदानीं यः साधकः अस्ति कर्मयोगद्वारा शुद्धान्तःकरणः सन् आध्यात्मिकयात्रायां ब्रह्मचिन्तने अर्थात आत्मचिन्तने प्रवृत्तः अस्ति। यथा यथा सः आत्मचिन्तने प्रवृत्तः भवति तथा तथा तस्य स्वाभाविकतया अनावश्यककर्माणि त्यक्तानि भवन्ति एव। परन्तु कानिचन विशिष्टकर्माणि सन्ति, यथा संध्यावन्दनम् इत्यादिकम् अथवा अग्निहोत्री अस्ति तस्य अग्निहोत्रकर्माणि भवन्ति। गृहस्य ज्येष्ठः अस्ति कानिचन उत्तरदायित्वानि अपि भवन्ति। तादृशानि यानि कर्माणि सन्ति तानि कर्माणि अपि एकवारं पार्श्वे संस्थाप्य सः केवलम् उपनिषद् वाक्यानां श्रवणं कुर्यात्, संपूर्णं समयम् आत्मचिन्तने दद्यात्। एतदर्थं तेन अन्यानि कर्माणि अपि पार्श्वे संस्थापनीयानि भवन्ति, सर्वाणि त्यक्तव्यानि भवन्ति। कानिचन कर्माणि सन्ति आसक्तिपूर्वकाणि भवन्ति, अतः तेषां विषये सम्यक् विचारं कृत्वा पूर्णतः आसक्तिः यथा गच्छेत् तथा प्रयासः अपि करणीयः भवति। अतः अत्र एतस्मिन् वाक्ये अस्ति दृढतरं कर्म आशु
संत्यज्यताम्। आशु इत्युक्ते त्वरितं शीघ्रं, दृढ़तरं कर्म, दृढ़तरं दृढ़ं दृढ़तरं दृढ़तमं तरप तमप प्रत्ययः, अर्थात कानिचन दृढ़ कर्माणि भवन्ति, कानिचन दृढ़तर कर्माणि भवन्ति, ततोपि अधिकं दृढ़म् इति भावः। अतः तानि कर्माणि अपि त्यक्तव्यानि। यदि कर्मणः विशेषणं दृढ़तरणम् इति स्वीकुर्मः तर्हि कर्म दृढ़मस्ति इति अभिप्रायः। कदाचित् कर्माणि दृढ़ानि न भवन्ति, परन्तु अस्माकं मनसः आलस्यम् अथवा आसक्तिः तथा भवति, वयं त्यक्तुं न इच्छामः। कर्म दृढ़ं नास्ति, परन्तु अस्माकं त्यक्तुं तत्र दृढ़ता नास्ति। अतः क्रियाविशेषणत्वेन अपि दृढ़तरम् इति स्वीकर्तुं शक्नुमः। दृढ़तरं कर्म यदि क्रियाविशेषणरूपेण स्वीकुर्मः तर्हि दृढ़तया कर्माणि त्यक्तव्यानि इत्यर्थः भवति। सोऽपि अर्थः उत्तमः अस्ति। आहत्य अभिप्रायः कः अस्ति? एवम् अन्ततो गत्वा साधकः स्वस्य आश्रम व्यवस्था दृष्ट्या वानप्रस्थाश्रमस्य अनन्तरं सन्न्यस्त आश्रमं प्रति सः प्रविशति। क्रमेण प्रवेशः, क्रम प्रवेशः इति तया दृष्ट्या। परन्तु मध्ये एव यस्मिन् कस्मिन्नपि आश्रमे यदि मनसि जगतः प्रति वैराग्यम् उत्पद्यते, जगतः विषयाः सर्वे अनित्याः इति पूर्वमेव यदि भवति, तदा सः तस्मात् स्थानात् अपि सन्यासं स्वीकर्तुं शक्नोति। अतः अत्र दृढ़तरं कर्म आशु संत्यज्यताम् इति कथनस्य अभिप्रायः अस्ति। तेन सन्यासः स्वीकरणीयः। सर्वकर्म सन्यास इति भावना अत्र सूचिता भवति। अतः गतपर्याये मया उक्तमासीत् सन्यासः अपि द्विधा भवति। एकं तु विविदिशा सन्यासः भवति, अपरं विद्वत् सन्यासः भवति। अतः विद्वत् सन्यासः विविदिशा सन्यासः इति एकवारम् अवगन्तव्यं भवति। विद्वत् सन्यासः इत्युक्ते आत्मज्ञान प्राप्ति अनन्तरं यः सन्यासः सः सन्यासः विद्वत् सन्यासः। अर्थात तेन श्रवणादि माध्यमेन विद्वत्ता प्राप्ता अस्ति, ज्ञानं प्राप्तमस्ति, जगतः अनर्थक्यं सः जानाति, मिथ्यात्वबोधः अस्ति, आत्मनः अद्वैत भावं सः जानाति। एवं चेत् सः यदा सन्यासं स्वीकरोति तदा विद्वत् सन्यासः इति उच्यते। अपरः सन्यासः इत्युक्ते तस्य तथा बोधः नास्ति, साक्षात्कार बोधः, परं बोधः अस्ति। श्रवणद्वारा सः ज्ञानं प्राप्तवान् अस्ति, दृढ़ ज्ञानं नास्ति। तर्हि ज्ञानं दृढं कर्तुं तदर्थं सः सर्वकर्माणि त्यक्त्वा सन्यासं स्वीकरोति। अथवा इदानीं ज्ञानमार्गे अस्ति, सः ज्ञानमार्गं प्रति पदं स्थापितवान् अस्ति, तस्य संपूर्णं कालं केवलम् उपनिषदादि श्रवण विषयेषु स्थापयितुं सः इच्छति, नेतुम् इच्छति। अतः सः अपि सर्वमपि व्यवहारं सर्वाणि कर्माणि त्यक्त्वा तदर्थम् उद्युक्तः भवति। एवम् एतादृशः यः साधकः, तस्य साधकस्य कृते यद्यपि सः आत्मज्ञानी विद्वान् नास्ति, तथापि सः सन्यासं स्वीकर्तुं शक्नोति। सः सन्यासः उच्यते विविदिशा सन्यासः। सन् प्रत्यय द्वारा
विविदिशा प्रत्यय से निर्माणं भवति। वेत्तुम इच्छा विविदिशा, आत्मानं वेत्तुम इच्छा इत्यर्थः, ब्रह्म वेत्तुम इच्छा इत्यर्थः, अतः विविदिशा इति उच्यते। विविदिशा संन्यासः, विविदिशा संन्यासस्य कश्चन क्रमः अस्ति। अंतःकरण शुद्धि यज्ञेन दानेन तपसा अनाशकेन इत्यादि रीत्या सः अंतःकरणं स्वीयं शुद्धं करोति। शुद्धांतःकरणे पावित्र्यं वर्धते, मनः पवित्रं भवति, बुद्धिः शुद्धा भवति, मनः सात्विकं भवति, बुद्धिः यद्यपि अंतःकरणं सत्वगुणस्यैव कार्यमस्ति तथापि मालिन्यं दूरं भवति। अतः शुद्धतामापाद्य आत्मजिज्ञासार्थं सः शास्त्रादि श्रवणं करोति। तस्य एतदेकमेव कार्यं भवति। आत्मज्ञान साधना, तस्मिन् पथि सः उद्युक्तः। आत्मज्ञान साधना इत्युक्ते, आत्मज्ञान साधना नाम यदा उपनिषदादीनां श्रवणं कुर्मः तदा काश्चन साधनाः तत्र निर्दिष्टाः भवन्ति, उपासनाः इति उच्यन्ते। यथा ओंकार साधना, ओंकार उपासना, यथा उपनिषदि उच्यते प्रणवो धनुष्यरो ह्यात्मा ब्रह्मतल्लक्ष्यमुच्यते, अप्रमत्तेन वेद्धव्यं शरवत्तन्मयो भवेत्। तो प्रणवः धनुः, ओंकारः धनुः इति भावना करणीया, धनुष्यमस्ति। शरः आत्मा, आत्मा बाणः अस्ति इति भावना करणीया। ओंकारस्य धनुष्यम् इति भावना कृत्वा ओंकारस्य उपरि बाणस्य आधानम्, आत्मनः आधानम्। अनन्तरं ब्रह्म लक्ष्यमस्ति, ब्रह्म तल्लक्ष्यम् उच्यते। लक्ष्यं ब्रह्म अस्ति, लक्ष्यं प्रति बाणं त्यक्तव्यम् इत्युक्ते आत्मानं लक्ष्यं प्रति, आत्मा इत्युक्ते जीवात्मा, जीवात्मानं लक्ष्यं प्रति नेतव्यम्। परन्तु कार्यं कथं करणीयम्? अप्रमत्तेन वेद्धव्यम्। यदि प्रमादः अस्ति तर्हि लक्ष्य सिद्धिः न भवति, जीवनानि समाप्तानि भवन्ति। अतः जीवने प्रमादं त्यक्त्वा, आलस्यम् इत्यादिकं सर्वं त्यक्त्वा तस्मिन् अस्माभिः रतैः भवितव्यं भवति। एवं ओंकार साधना अस्ति, प्रणव साधना इति उच्यते। अथवा भिन्न भिन्नाः प्रक्रियाः सन्ति, भिन्न भिन्न प्रक्रिया द्वारा अस्माभिः आत्मज्ञानम्, आत्मसाक्षात्कारः प्राप्तव्यः भवति। उदाहरणं यथा मानमेय प्रक्रिया अस्ति, अध्यास अध्यारोप अनन्तरं तस्य प्रतिनयनम् इति इत्यादि प्रक्रियाः सन्ति। एवं भिन्न भिन्न प्रक्रियाः भवन्ति। कदाचित् समयं प्राप्य उपनिषदादि अध्ययन समये वयं प्रक्रियाणां विषये चिन्तनं कुर्मः। इदानीम् आशयः कः अस्ति? आत्मज्ञान साधना तेन साधकेन आरब्धव्या, आरभ्यते अपि। मध्ये गुरुशुश्रूषा इत्यपि अवधानस्य विषयः अस्ति। गुरुशुश्रूषा अर्थात् गुरोः पादसेवा इति, पादचम्पी इति अर्थः नास्ति। गुरोः सदा सर्वदा एका इच्छा भवति, तस्य समीपे ये केऽपि परिजनाः सन्ति, अन्तेवासिनः सन्ति, ते सर्वेपि मोक्षं प्राप्नुयुः, आत्मज्ञानं प्राप्नुयुः इति गुरोः भावना भवति। अतः गुरुः सर्वदा तथा इच्छति, येन एषः एतस्मिन् मार्गे रतः भवेत्। यदि कश्चन तथा तस्मिन् मार्गे न प्रवर्तते तदा गुरुः आदेशं तु न करोति, परन्तु गुरुः अपेक्षां श्रावयति, एवं करणीयम्, एवं क्रियते चेत् वरम्, एवं चेत् आत्मकल्याणं भवति।
इति एकम, अर्थात गुरोः इच्छा पालनम, गुरोः इच्छा इत्युक्ते आत्मज्ञान प्राप्तये एव अस्ति। अन्यदस्ति गुरोः समीपे स्थित्वा परिसरे तस्मिन् स्थाने या कापि सेवा कर्मयोग दृष्ट्या कर्म पूजा इति कर्तुं शक्यते। यथा पुष्पाणि सन्ति तर्हि जलसेचनं, वृक्षाः सन्ति चेत् जलसेचनं, किंचित परिसर स्वच्छता इत्यादि, मालिन्य निराकरणम् इत्यादीनि अपि कार्याणि भवन्ति। एवं बहुविध कार्याणि सन्ति यद्द्वारा गुरोः प्रसन्नता प्राप्यते। गुरुः यदा प्रसन्नः भवति तदा सः सम्यक्तया उपदिशति। अन्यथा शिष्यस्य सम्यक् मानसिकता नास्ति, कारणं शिष्यस्य मनसः चाञ्चल्यम् एव गुरोः अप्रसन्नतायाः कारणमस्ति। मनः यदि स्थिरं नास्ति, मनसः यदि चाञ्चल्यम् अस्ति, तर्हि गुरुः सम्यक् उपदेशं कर्तुं न शक्नोति। उपदिशति चेदपि अर्थः न सरति। अतः गुरुः तथा इच्छति। यदि गुरुः प्रसन्नः भवति तस्य अर्थः अस्ति शिष्यस्य व्यवहारेषु महत् परिवर्तनम् अस्ति। अतः प्रसन्नः गुरुः शिष्यस्य मनसि स्थिरता विद्यते इति विचिन्त्य उपदेशं करोति। उपदेशं करोति चेत् फलीभूतं भवति। अतः गुरु शुश्रूषया विद्या इति उच्यते। गुरु शुश्रूषा द्वारा विद्या प्राप्यते। एवं चेत् शिष्यस्यपि प्रश्नाः भवन्ति, संशयाः भवन्ति। शिष्यः यदा प्रश्नं पृच्छति संशयस्य निराकरणं गुरुः करोति। गुरुमुखात् शास्त्रश्रवणं प्राप्तव्यम्। एषः क्रमः अस्ति। इदानीम् एषः यः साधकः अस्ति, योगी अस्ति, से जो मनकर श्लोकटर नहीं की श्लोकटर जो मनकर विविदिशा सन्यासः विविध सन्यास तार डिटेलिंग कर कृपया माइक साइलेंट कुर्वन्तु। ओहो अस्तु। अतः सः साधकः इदानीं कस्याम् अवस्थायाम् अस्ति इति द्रष्टव्यम्। यदि साधकः विविदिशा अवस्थायाम् अस्ति तर्हि सः आरुक्षुः मुनिः इति उच्यते। भगवद्गीतायां यथा उक्तम्। यदि सः विद्वान् अस्ति तर्हि योगारूढः इति उच्यते। कृपया माइक म्यूट करोतु। माइक म्यूट कुर्वन्तु, ध्वनिः श्रूयते। एकवारं विक्षेपः भवति चेत् लिंक गच्छति, अतः क्षम्यताम्। यः साधकः आरंभ अवस्थायाम् अस्ति, विविदिशा अवस्थायाम् अस्ति, सः एव आरुरुक्षुः, आरोढुम् इच्छुः, आरुरुक्षुः इति भगवद्गीतायां भगवान् श्रीकृष्णः वदति। पुनश्च यः विद्वान् अस्ति, तत्त्ववित् अस्ति, सः एव योगारूढः इति उच्यते। अतः आरुरुक्षोर्मुनेर्योगं कर्म कारणम् उच्यते। तेषां कृते कर्माणि उच्यन्ते, अर्थात अंतःकरण शुद्ध्यादि द्वारा तेन योग साधना योगी योगित्वं प्राप्तव्यम्। पुनः तस्यैव यदा सः योगारूढः भवति तदा शमः कारणम् उच्यते। तात्पर्यं किमस्ति? यः विविदिशा अस्ति, विविदिषुः अस्ति, विविदिशा संन्यास विविदिशावस्थायाम् अस्ति, सः चित्तशुद्धि द्वारा चित्त नैश्चल्यं प्राप्नोति। अतः चित्तशुद्धिः चित्त नैश्चल्यं योगः इति उच्यते।
योगशास्त्रे अपि योगश्चित्तवृत्ति निरोधः इति उच्यते। तात्पर्यं किमस्ति? विविधिषु सन्यासी क्रमशः चित्तशुद्धिं प्राप्नोति, चित्तशुद्धिं प्राप्य तत्त्वविचारं प्रति उन्मुखता प्राप्यते, उन्मुखः भवति, तत्त्वविचारं करोति, तत्त्वविचार द्वारा सः सन्यासं स्वीकरोति, विविदिशा सन्यासः। तस्य मनसि आरंभे विविदिशा उत्पद्यते, अनन्तरं तत्पूर्तये सः सन्यासं करोति। सन्यासं कर्तुम् अध्ययनादि कर्तुं सः गुरूपसदनं करोति, गुरोः समीपं गच्छति, तत्र तिष्ठति। मुण्डक उपनिषदि एकः क्रमः उच्यते। कश्चन साधकः स्वर्गलोकं प्राप्तुम् अर्थात् स्वर्गलोकस्य सुखं प्राप्तुं सः साधनां करोति, यज्ञयागादिकं करोति। स्वर्गलोकस्य सुखं यदस्ति तद एतस्मिन् लोके आजीवनं साधना करणीया, अनन्तरं देहत्यागं कृत्वा स्वर्गलोकं प्रति गम्यते। स्वर्गलोकस्य सुखं भुक्त्वा यदा पुण्यं समाप्तं भवति, क्षीणे पुण्ये मृत्युलोकं विशन्ति, पुनः आगच्छति, सः मृत्युलोकम् आगच्छति। अतः आशयः कः अस्ति? सः आजीवनं कष्टसाध्यं कार्यं कुर्वन् विचारं करोति, शास्त्रं पठितवान् अस्ति, सर्वाणि अपि कर्माणि अन्ततो गत्वा नश्यन्ते, स्वर्गलोकं प्राप्यपि स्वर्गलोके एव सदा सर्वदा स्थातुं न शक्यते, पुण्यकर्माणि समाप्तानि भवन्ति, पुनः एतद् लोकं प्रति एव तेन आगन्तव्यं भवति, आगत्य पुनः 1 2 3 4 ABCD करणीयं भवति। एवं चिन्तयित्वा तस्य मनसि प्रश्नः भवति, तर्हि नित्यं सुखं किम्? अतः नित्यस्य सुखस्य कृते सः यदा विचारं करोति तदा शास्त्राणि किं वदन्ति? शास्त्राणि वदन्ति नित्यं सुखं तु नित्यात्मना एव शक्यते। अनात्मा अनित्यमस्ति, अनात्मना नित्यस्य सुखस्य अपेक्षा एव वृथा अस्ति। एतदर्थं मन्त्रः उच्यते, परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्ति अकृतः कृतेन। अर्थात ब्राह्मणः लोकान् कर्मचितान् लोकान् परीक्ष्य, सर्वेपि लोकाः कर्म द्वारा एव प्राप्यन्ते, अतः कर्मचित लोकः कर्मणा एव चीयते, स्वीक्रियते, प्राप्यते, चयनं क्रियते इत्यर्थः। अतः कर्मचितान् लोकान् परीक्ष्य तद्विषये सम्यक् विचारं कृत्वा, यतः सर्वाणि कर्माणि अनित्यानि, अनित्यकर्मणां फलम् अनित्यमेव, सर्वे लोकाः अपि अनित्याः एव, अनित्यं लोकं प्राप्य पुनः आगन्तव्यमेव, वारं वारं सः एव क्रमः, तेन नित्यसुखं कदापि न प्राप्यते। एवं विचारं कृत्वा परीक्ष्य निर्वेदमायात्, निर्वेदम् इत्युक्ते सन्यासं, सः वैराग्यं प्राप्नुयात्, वैराग्यं प्राप्य कथं? नास्ति अकृतः कृतेन, कृतेन कर्मणा, अकृतः इत्युक्ते मोक्षः नास्ति, कर्म द्वारा मोक्षस्य प्राप्तिः नास्त्येव। तर्हि मोक्षस्य प्राप्तिः कथं? शास्त्राणि वदन्ति ज्ञानद्वारा एव, ऋते ज्ञानान्न मुक्तिः, ज्ञानद्वारा एव मुक्तिः अस्ति। तदर्थं तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत्। कथं गच्छेत्? समित्पाणिः। कुत्र गच्छेत्? श्रोत्रियं ब्रह्मनिष्ठं गुरुं। तद्विज्ञानार्थं अर्थात मोक्ष ज्ञान प्राप्तये सः श्रोत्रियं ब्रह्मनिष्ठं गुरुं प्रति गच्छेत्। कथं गच्छेत्? समित्पाणिः, पाणौ समिधायस्य सः समित्पाणिः, स्वहस्ते अर्थात हस्तद्वये समिधाः स्वीकृत्य गच्छेत्। काष्ठं शुष्ककाष्ठम् इति उच्यते अथवा पलाशम् इति उच्यते।
शुष्क काष्ठस्य विप्रायः अस्ति गुरुः तस्य हस्ते समिधां दृष्ट्वा विचारं करोति एषः स्वस्य जीवने सर्वान् विषयान् शुष्कीकृतवान् अस्ति, अर्थात विषयान् प्रति एतस्य लालसाः न सन्ति, एषः वैराग्य संपन्नः अस्ति। एवं चेत् गुरुः तस्य स्वागतं करोति, प्रश्नानां निराकरणं करोति, तम् उपदिशति अपि। एवं रीत्या सः प्राप्नोति गुरोः समीपम् इति उच्यते। यदा गुरोः समीपं प्राप्नोति तदा एव उच्यते गुरूपसदनम्। अग्रिम सोपानं वयं पश्यामः, तत्र गुरूपसदन सोपानम् अस्ति। पश्यामः, मंत्र श्लोके अस्ति कर्मासु संत्यज्यतां तदनन्तरम् अस्ति सद्विद्वान् उपसृप्यताम्। सद्विद्वान् अर्थात ब्रह्मनिष्ठः गुरुः। यः ब्रह्मनिष्ठः गुरुः अस्ति सः एव सद्विद्वान्। सद्विद्वान् उपसृप्यताम् अर्थात तस्य समीपं गम्यताम्। तस्य नामेव अस्ति गुरूपसदनम्। एवं साधकः द्वादश साधना द्वारा, द्वादश तमीया साधना अस्ति, द्वादश एतेन किं प्राप्नोति, सः आत्मजिज्ञासायाः तीव्रतां प्राप्य पूर्णविरक्तः सन् गुरोः अन्वेषणं करोति, गुरोः समीपं गच्छति, आत्मज्ञान प्राप्तये उपनिषत् श्रवणाय। उपनिषत् श्रवण द्वारा एव मोक्ष प्राप्ति ही, अर्थात ज्ञान द्वारा एव मोक्ष प्राप्ति ही, ऋते ज्ञानात् न मुक्ति ही इति वाक्यम उपनिषद वाक्यमेव अस्ति। एतदर्थं सः गुरोः समीपं गच्छति। गणितं पठितुं गणितस्य ज्ञाता यथा अपेक्षितः तथैव ब्रह्मज्ञानाय ब्रह्मवित् आवश्यकः एव। अन्यथा वयं पुस्तकं स्वीकृत्य पठितुं शक्नुमः, अनुवादं पठामः, अनुवाद द्वारा बहुवारं शब्दाः स्पष्टाः न भवन्ति, शब्दाः आत्मानं न उद्घाटयन्ति, शब्दानाम् अर्थं वयं सम्यक्तया अवगन्तुं न शक्नुमः। अन्यत् किमस्ति, गुरुः यदा पाठयति तर्हि गुरोः आत्मनः यत् सत्त्वम् अस्ति तस्य सत्त्वस्य प्रभावेण शिष्यस्य मनसि शान्तिः दृश्यते, लभ्यते। शिष्यस्य शान्तं मनः उपदेशं साक्षात् शृणोति। पुस्तकेषु तादृश सत्त्वं न उपलभ्यते। अतः शिष्यस्य मनः यदि शान्तमस्ति तर्हि पुस्तके विद्यमानम् एकैकम् अक्षरं सम्यक् पठति, अन्यथा अक्षरमपि सम्यक् पठितुं न शक्नोति। भिन्नं शब्दं पठति, विद्यमानं शब्दं दृष्ट्वा भिन्नम् अक्षरं चिन्तयति। एवम् एकं कारणं। द्वितीयं, यदा जिज्ञासा भवति तदा जिज्ञासायाः समाधानं कर्तुं तदा न शक्यते। अस्तु, इदानीम् ऑडियो रेकॉर्डिंग, वीडियो रेकॉर्डिंग इत्यादिकं लभ्यते। नो डाउट एकं माध्यमम् अस्ति, तद्वारा अपि अस्माभिः अध्ययनं कर्तुं शक्यते। परन्तु तत्रापि काश्चन न्यूनताः भवन्ति। न्यूनताः इत्युक्ते चक्षु संबंधः न भवति, आई कांटेक्ट। यावत् कालपर्यन्तं चक्षु संबंधः न भवति तावत् कालपर्यन्तं विषयाः सम्यक्तया प्रविष्टाः अपि न भवन्ति। एतदपि
बहु सत्यविषयः अस्ति, अनुभवस्य आधारेण ज्ञातुं शक्यते। अतः गुरोः समीपं गत्वा किञ्चित् अभ्यासः करणीयः, कञ्चित् कालं वासः करणीयः, तत्र उपनिषदध्ययनं करणीयम्। इदानीम् अस्तु उपकरणमाध्यमेनापि अध्ययनं कर्तुं शक्यते, परन्तु मध्ये मध्ये यदा कदापि अवसरः लभ्यते, कानिचन दिनानि गत्वा साक्षात् संवादः, साक्षात् प्रश्नाः अपि करणीयाः भवन्ति। यदा प्रश्नं कुर्मः तदा उपप्रश्नाः उद्भवन्ति। एकस्य प्रश्नस्य समाधानस्य अनन्तरम् अन्ये प्रश्नाः उद्भवन्ति। गृहे स्थित्वा एकः एव प्रश्नः उद्भवति, तस्य प्रश्नस्य समाधानं यावत् कालं न भवति, अन्ये प्रश्नाः अपि न उद्भवन्ति। अथवा एकः अर्थात् द्वित्रः प्रश्नाः सन्ति चेत् पुनः 100 प्रश्नाः भवितुं नार्हन्ति। समाधानं प्राप्य एव प्रश्नानाम् उत्पत्तिः अपि भवति, तदा संशयस्य निवारणं भवति। अतः अध्यात्मयात्रायां गुरोः सान्निध्यं, गुरुमुखात् श्रवणं महदावश्यकं भवति। बहवः विषयाः सन्ति, गुरुः स्पष्टतया तद् वक्तुं शक्नोति, वयं स्वयमेव तत् स्पष्टतया वक्तुं न शक्नुमः। परन्तु शास्त्रेषु गुरुः अपि कीदृशः भवेत् इति उच्यते। श्रोत्रियः ब्रह्मनिष्ठः गुरुः, यः उपनिषदादिज्ञानम् अर्थात् तत् पाठयितुं तस्य सामर्थ्यमस्ति, वेदाध्ययनं कृतवान् अस्ति, संस्कृतं जानाति इति अस्ति श्रोत्रियः। श्रुति अवधारणम् अस्ति तस्य। पुनः न केवलं श्रोत्रियः पर्याप्तः, बहवः ब्राह्मणाः श्रोत्रियाः एव इति उच्यन्ते, कारणं ते श्रुतेः वेदस्य अध्ययनं कृतवन्तः भवन्ति, परन्तु तेषां जीवनं कर्मकाण्डेषु रतं जीवनमस्ति। अतः तत् सामर्थ्यं तेषु न भवति। तदर्थं किम् आवश्यकमस्ति? ब्रह्मनिष्ठोऽपि आवश्यकः। यदि ब्रह्मनिष्ठः अस्ति, ब्रह्मणि नितरां तिष्ठति इति ब्रह्मनिष्ठः, यः यस्य जीवने सदा सर्वदा ब्रह्म भावना अस्ति, सः श्रोत्रियः ब्रह्मनिष्ठः गुरुः सम्यक् एकैकस्य वाक्यस्य यत् मर्म अस्ति, यः गूढार्थः अस्ति, तत् सः वक्तुं शक्नोति। एवं ब्रह्मवित् गुरुः आवश्यकः एव इति पदस्य तात्पर्यमस्ति। ज्ञानं लौकिकं वा आध्यात्मिकं वा भवतु, गुरोः सान्निध्यम् आवश्यकमेव। लौकिकं ज्ञानं पठितुमपि जनाः ट्यूशन् गच्छन्ति, विद्यालयं गच्छन्ति। इदानीं जीवनस्य महत् ज्ञानम् अस्ति, तत् पठितुं वयं यदि समयं न दद्मः, तादृशं किमपि न कुर्मः चेत् कथं ज्ञानं प्राप्तुं शक्यते? लौकिकं ज्ञानं तु अनेकशः ज्ञानानि सन्ति। एतद् एकमेव ज्ञानं ज्ञातं चेत् सर्वं ज्ञातम् इति भवति। एकेन विज्ञातेन सर्वमिदं विज्ञातं भवति इति वेदवाक्यमस्ति, उच्यते। पश्यतु, महाभारतयुद्धे किं कर्तव्य विमूढः अर्जुनः अपि श्रीकृष्णं प्रति स्वस्य भावं ज्ञापयति। शिष्यस्तेहं शाधिमां त्वां प्रपन्नं। कथं? सः एव अर्जुनः कृष्णस्य बाल्यसखा, बाल्यकालात् कृष्ण समीपे एव आसीत्। अनन्तरमपि सदा सर्वदा कृष्णस्य मार्गदर्शनं प्राप्यते स्म, परन्तु मित्रभावेन। मित्रभावेन कोऽपि वदति चेत् तत्र मित्रभावेन एव स्वीकरणं भवति, गुरुभावेन नास्ति। यदा गुरुभावः भवति तदा तत्र इतोपि अन्ये गुणाः भवन्ति। गुरुभावः भवति चेत्
आदरभावः, श्रद्धाभावः, प्रेम, भक्तिः इत्यादि गुणाः तत्र निहिताः भवन्ति। मित्रभावः चेत् आदरः अस्ति नास्ति, कदाचित् मित्रस्य अनादरः अपि भवितुमर्हति। मित्रस्य सर्वाणि वाक्यानि श्रोतव्यानि इति न भवन्ति, कदाचित् किमपि श्रूयते किमपि नापि श्रूयते। मित्रेण सह तर्कवितर्कः अपि क्रियते, कदाचित् कुतर्कः अपि क्रियते, गुरुणा सह तद् न भवति। अतः अर्जुनः अपि मित्रत्वेन यावत् कालं व्यवहरति स्म तावत् कालं गुरुरूपेण कृष्णः किमपि न उपदिष्टवान्। परन्तु यदा अर्जुनः वदति शिष्यस्तेहं साधि मां त्वां प्रपन्नम्, अहं भवतः शरणे अस्मि, शिष्यः ते अहं शिष्यः, अतः मां साधि, साधि अर्थात मम उपरि शासनं करोतु, उपदिशतु इत्यर्थः। भगवद्गीतायां भगवान् श्रीकृष्णः अपि वदति तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। तद्विद्धि, तद् जानीहि, कथं? प्रणिपातेन परिप्रश्नेन सेवया। त्रयः गुणाः अत्र सूचिताः। त्रिषु गुणेषु प्रायः सर्वे गुणाः गच्छन्ति। उपदेक्ष्यन्ति ते ज्ञानं, ते ज्ञानिनः ज्ञानं ते उपदेक्ष्यन्ति। कीदृशाः ज्ञानिनः? तत्त्वदर्शिनः, ये तत्त्वं जानन्ति इति। अतः एकैकमपि वयम् अंशं पश्यामः। प्रणिपातः इति किं, परिप्रश्नः इति किं, सेवा इति किम्, एकैकम् अंशमपि किञ्चित् वयं विचारयामः। प्रणिपातेन तद्विद्धि इति किं? पश्यतु, प्रणिपातः इत्युक्ते नमनं, साष्टाङ्गं प्रणामः इति उच्यते। साष्टाङ्गं प्रणतिः, साष्टाङ्गं प्रणतिः इत्युक्ते उरसा शिरसा दृष्ट्या वचसा मनसा तथा पद्भ्यां कराभ्यां जानुभ्यां प्रणामोष्टांग उच्यते। एषः प्रणामः अष्टांग प्रणामः उच्यते। कानि अष्टांगानि? उरः, उरसा वंदनम, वक्षस्थलं, शिरसा, शिरः, शिरसा वंदनम अर्थात वक्षस्थलं, तेन सह शिरः अपि, दृष्ट्या, दृष्ट्या अर्थात नेत्रे, नेत्रद्वयमपि, वचसा इत्युक्ते वाण्या, वाणी अपि। यदा प्रणामं कुर्मः तदा केवलं मौनेन प्रणामं कुर्मः, सोऽपि प्रणामः भवति, परन्तु तस्मिन् समये प्रणमामि गुरुवर्य इत्यादि शब्दं किमपि शब्दः कश्चन उच्चारणीयः, तदर्थमस्ति वचसा। अष्टांगेषु वाणी अपि स्वीक्रियते। मनसा, मनः अपि भवेत्। बहुवारं किं भवति, बहवः भवन्ति प्रणामं कर्तुं न इच्छन्ति, तेषाम् अहङ्कारः, परन्तु विद्यमानाः सर्वेपि प्रणामं कुर्वन्ति। सः एकः एव यदा तिष्ठति तदा सः किं कुर्यात्? अनन्यगत्यकया सोऽपि प्रणामं करोति। तथा प्रणामः चेत् मनसा नास्ति, प्रणामे मनः अपि भवेत्। अतः मनसा। पद्भ्यां, पादद्वयमपि, कराभ्यां, हस्तद्वयमपि, जानुभ्यां, तस्य जानुनी अपि, एवं सर्वेपि शरीरस्य भागाः, सर्वाणि अंगानि भूमौ दण्डवत् यदा भवति तदा सः दण्डवत् प्रणामः एव अष्टांग प्रणामः इति उच्यते। साष्टांग प्रणतिः प्रणिपातेन गुरोः समीपं गत्वा यदि वयं
एवमेव हे गुरु एतदुत्तरं ददातु। तर्हि सः प्रश्नः इति न उच्यते, सः तु तस्य उपरि अत्याचारः अस्ति। अतः शास्त्राणि वदन्ति न पृष्टे कस्यचित् ब्रूयात् न चान्यायेन पृच्छतः। यदि कोऽपि न पृच्छति तर्हि गुरुः कदापि उत्तरं न ददाति एव। एतस्य पालनं महाभारतस्य पात्रं सहदेवः। सहदेवं प्रति यावत् कालं कोऽपि प्रश्नं न करोति स्म, सः न वदति स्म। सामान्य व्यवहारः अस्ति। ज्योतिष्कः अपि तथा व्यवहारं पालयति। न पृष्टे अपृष्टे न पृष्टे इति अपृष्टे, यावत् कालपर्यन्तं कोऽपि न पृच्छति उत्तरं न दातव्यं। न च अन्यायेन पृच्छतः, कोऽपि अन्यायेन पृच्छति चेदपि उत्तरं न दातव्यं। कोऽपि बलात् पृच्छति चेदपि उत्तरं न। अतः गुरुः तादृश प्रश्नस्य उत्तरं कदापि न ददाति। अभिप्रायः कः अस्ति? अस्माकं अंतरमनसि विनम्रता शरीरद्वारा अपि प्रकटिता भवेत्। अतः विनम्रता पूर्वकं तस्य पुरतः गत्वा यदा वयं संशयं ज्ञातुम् इच्छामः तदा सः निराकरणं ददाति। आत्मनः विषये अनेके भ्रमाः सन्ति। प्रश्नाः कीदृशाः भवन्ति तस्य किञ्चित् आत्मनः विषये अनेके भ्रमाः सन्ति। के भ्रमाः सन्ति? ब्राह्मणोऽहं, क्षत्रियोऽहं, कृष्णोऽहं, गौरोऽहं, अहं स्त्री, अहं पुरुषः, अहं बुद्धिमान्, अहम् अल्पज्ञः इति। अतः ब्राह्मणोऽहं शरीरं स्वीकृत्य ब्राह्मणः क्षत्रियः इति, शरीरम् अर्थात् स्थूलदेहं स्वीकृत्य स्थूलोपाधिं स्वीकृत्य अहंकारः अस्ति। कृष्णोऽहं गौरोऽहं गुणान् स्वीकृत्य वर्णं स्वीकृत्य अहंकारः अस्ति। एषः भ्रमः। आत्मनि न तु जातित्वम् अस्ति, आत्मनि न गुणाः सन्ति, अतः आत्मा निर्गुणः इति उच्यते। पुनः अहं स्त्री, अहं पुरुषः इत्यापि भावना, वो दृढ़ भावना भवति। आत्मा न तु स्त्री अस्ति न पुरुषः अस्ति। अतः आत्मा विषये सर्वलिंगेषु शब्दानां व्यवहारः अस्ति। यथा आत्मा पुल्लिंगे, चैतन्यं स्त्रीलिंगे, चैतन्यं नपुंसकलिंगे, चितिः स्त्रीलिंगे, चेतनः चेतनं वा। एवं ब्रह्म विषये ये शब्दाः सन्ति, आत्मनः पर्यायवाची शब्दाः सन्ति, सर्वेषु लिंगेषु सन्ति। यतः आत्मनः किमपि लिंगमेव नास्ति। आत्मा स्त्री वा पुरुषो वा किमपि भवितुं नार्हति, परन्तु अस्माकं मनसि एषः दृढभावना अस्ति। एषा दृढभावना सत्यभावना नास्ति, भ्रमः एव अस्ति। अहं स्त्री, अहं पुरुषः, अहं बुद्धिमान्, इन्द्रियाणि स्वीकृत्य मनः स्वीकृत्य बुद्धिं स्वीकृत्य अपि अहं बुद्धिमान्, अहम् अल्पज्ञः इति विविधरीत्या यदा इंद्रिय उपाधित्वेन चिन्तयामः तदा अहं काणः, अहं बधिरः, अहं खंजः इत्यादि रीत्या यदि मनः बुद्धिः इत्यादि उपाधयः सन्ति, इत्यादयः तान् स्वीकृत्य चिन्तयामः चेत् अहं मंदबुद्धिः, अहं बुद्धिमान्, अहं तेजस्वी एवं भ्रमः अस्ति। आत्मा तु आत्मा एव अस्ति। एते केपि तत्र भावाः तत्र न सन्ति एव। शरीरं देहं स्वीकृत्य चिन्तयामः, अहं ब्राह्मणः क्षत्रियः, देहस्य नाम्ना परिचयं कुर्मः, अहम् अमुकः। एवं अस्माकं सर्वेषाम् अनेके भ्रमाः भवन्ति। एतेषां भ्रमाणां निरसनाय कश्चन गुरुः उपदेष्टा आवश्यकः, सद्विद्वान् आवश्यकः अस्ति। अतः सद्विद्वान् एव एताः वृथा भ्रमणाः याः सन्ति ताः अपनेतुं शक्नोति।
वयं स्तोत्राणि तु वयं प्रतिदिनं पठामः, अध्ययनं कुर्मः। अहं मनः नास्मि, अहम् इन्द्रियाणि नास्मि, अहं श्रोत्रं नास्मि, अहं त्वक् नास्मि, अहं चक्षुः नास्मि इत्यादि रूपेण वयं पठनं कुर्मः। परन्तु अहं श्रोत्रं कथं नास्मि, अहं मनः कथं नास्मि, अहम् इन्द्रियाणि अहं नास्मि चेत् अहं कथं नास्मि। अहं तदारोपद्वारा एव स्वस्य परिचयं कारयामि। अहं तु बुद्धिमान् अस्मि इति वदामि चेत् अहं बुद्धिः नास्मि इति कथं वक्तुं शक्यते? बुद्धिः अहं नास्मि, परन्तु अहं बुद्धिमान् अस्मि। अहं धनवान् अस्मि, अहं धनं, मम समीपे धनं नास्ति, परन्तु अहं धनवान् अस्मि। धनं नास्ति चेत् धनवान् कथं भवति? बुद्धिः नास्ति चेत् बुद्धिमान् कथं भवति? पुनः अहं बुद्धिमान् अस्मि इति वदति चेत् बुद्धिसम्पन्नः अहम् इत्युक्ते बुद्धिः, मनः, इन्द्रियाणि, अहं कृष्णः, गौरः इत्यादि रीत्या यदा यदा वयं चिन्तयामः तदा आत्मनः उपरि एतेषां सर्वेषाम् अनात्मनाम् आरोपः अस्ति। तद् अपनेतुं कश्चन विद्वान् आवश्यकः अस्ति, उपनिषद् वेत्ता आवश्यकः भवति। सः यदा अस्माकं संशयानां निराकरणं करोति तदा एव वयं तद्विषये सम्यक् संशयरहिताः भवामः। एवम् एते गुणाः सन्ति। पुनः अग्रे अन्ये केचन गुणाः दर्शिताः भवन्ति। अग्रिमपर्याये तेषां विषये वयं चिन्तनं करिष्यामः। इदानीं यदि प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुमः। अन्तिम 10 निमेषाः सन्ति। कृपया ये केऽपि प्रष्टुम् इच्छन्ति पृच्छन्तु। स्वस्य वीडियो अनन्तरम् ऑडियो द्वयमपि कृत्वा प्रष्टुं शक्यते। न चेत् अहं पृच्छामि। नमस्ते स्वामीजी। नमस्ते। उभयोः संन्यास द्विविधा इति भवान् उक्तवान् किल, तत्र उभयोः भेदः कः? एकस्मिन् संन्यासविषये तु वेतुम् इच्छति, उभयमपि समानरीत्या एव भासते किल? न विविदिषा संन्यासः विद्वत् संन्यासः इति यदा उच्यते, तो विद्वत् संन्यासः इत्युक्ते ज्ञानोत्तर काल संन्यासः। यदा ज्ञानम् उत्पन्नं साक्षात्कारः अभवत्, अहं ब्रह्मास्मि इति भावना प्राप्ता, अनन्तरं सर्वाणि कर्माणि स्वयमेव त्यक्तानि भवन्ति। एवं चेत् सः शास्त्रदृष्ट्या संन्यास विधिं प्राप्नोति, संन्यासं स्वीकरोति। तदस्ति विद्वत् संन्यासः। इदानीं विद्वान् नास्ति इत्युक्ते साक्षात्कारकृत जनः नास्ति, अहं ब्रह्मास्मि इति भावना तस्य दृढा नास्ति, परन्तु आत्मा एव परमानंद सागरः अस्ति, आत्मा एव सुख सागरः अस्ति, आत्मा एव ज्ञान सागरः अस्ति। अतः सच्चिदानन्दः इति उच्यते। सत्स्वरूपः, चित्स्वरूपः, आनन्दस्वरूपः। सत्स्वरूपः इत्युक्ते नित्यमात्मा, चित्स्वरूपः इत्युक्ते ज्ञान रूप आत्मा,
पुनः आनंद स्वरूपः इत्युक्ते सुखरूप आत्मा। आत्मानं विहाय जगति यत्किमपि अस्ति विद्यमानम् अनुभवस्य विषयः सर्वः अपि अनात्म क्षेत्रे अस्ति। अनात्म क्षेत्रे स्थिरं किमपि नास्ति। सर्वदा श्रमः, सर्वदा दुःखं, सुखमपि अस्ति, परन्तु सत्सर्वमपि क्षणिकम् अस्ति। तत्सर्वं निरन्तरं नित्यं सुखं तु केवलम् आत्मनि एव अस्ति इति बोधः तस्य अस्ति। परन्तु आत्मबोधः पूर्णतया नास्ति। एवं चेत अनात्म क्षेत्रं सर्वमपि त्यक्त्वा केवलम् आत्मक्षेत्रे इदानीं सः प्रयासार्थं प्रयतते। अतः तस्य कृते अपि शास्त्रेषु सर्वकर्मणां संन्यासस्य विधानम् अस्ति। यदि एवं नास्ति तर्हि कर्मसंन्यासस्य विधानं नास्ति एव। भगवद्गीतायाः प्रत्यक्षम् उदाहरणम् अस्ति। अर्जुनः वारं वारं वदति संन्यासं स्वीकर्तुं, तथापि भगवान् श्रीकृष्णः वारं वारं वदति द्वयोः मध्ये श्रेष्ठं ज्ञानम् अस्ति, परन्तु भवता तु कर्मयोगः करणीयः। वारं वारम् एकः प्रश्नः, तद् द्वयोः मध्ये किं योग्यम् इति वदतु, तद् मया करणीयम्। एवं प्रश्नः अस्ति चेदपि उत्तरं तु किं? यद्यपि ज्ञानं श्रेष्ठम् अस्ति, तथापि कर्मयोग दृष्ट्या एव भवता जीवनं करणीयम्। इदानीं कर्मयोग पालनम् एव करणीयमस्ति। किमर्थम्? अर्जुनस्य सा स्थितिः नास्ति। अर्जुनः ज्ञानस्य अधिकारी नास्ति। यावत् कालपर्यन्तम् अंतःकरणं शुद्धं न भवति, ज्ञानं न शक्यते, न उत्पद्यते एव। अतः अंतःशुद्धिः आवश्यकी अस्ति। परन्तु ज्ञानार्थं सर्वाणि कर्माणि त्यक्त्वा अपि तत् मार्गं प्रति प्रवेशस्य विधानम् अस्ति। अतः तदर्थम् उच्यते विविदिशा सन्न्यासः। विविदिशा सन्न्यासिनां संख्या अधिका अस्ति समाजे। सर्वेपि आत्मसाक्षात्कारे कृताः सन्न्यासिनः न सन्ति। केचन स्युः, वयं ज्ञातुमपि न शक्नुमः, कारणं तानि लक्षणानि तथा भवन्ति येन वयम् अन्यस्मिन् तानि लक्षणानि सन्ति वा न सन्ति इति निर्धारणं कर्तुं न शक्नुमः। मयि सन्ति वा न सन्ति तस्य निर्धारणं वयं कर्तुं शक्नुमः। द्वयोः अन्तरम् एतदेव अस्ति। ज्ञानोत्तरकालपूर्वसन्न्यासः विविदिशा सन्न्यासः, ज्ञानोत्तरकाल अनन्तरसन्न्यासः विद्वत्सन्न्यासः इति स्पष्टव्याख्या। अवगतं वा? अवगतं, किन्तु कथं जानीमः इदानीं वयं विविदिशा मार्गे स्मः वा इति? तत् आत्मशुद्धि अस्ति वा इति कथं जानीमः? पश्यतु, यदा जीवने आदिनं यस्मिन्नपि कस्मिन् व्यवहारे मुखतः असत्यं नागच्छति, तदा अंतिम पर्यायः, अंतिम परीक्षणम् अस्ति आत्मशुद्धिः। अंतःकरण शुद्धिः। आत्मशुद्धि इत्युक्ते जीवात्मा, अंतःकरण शुद्धि। अंतःकरणं 100% प्योर इति वक्तुं तदा शक्यते यदा यादृशः अपि कालः भवतु, यादृशमपि कष्टं भवतु, मृत्युः अपि अस्ति चेदपि मुखात् असत्यं नागच्छति। एतत् लास्ट अस्ति। एतस्मात् पूर्वं बहवः सन्ति। उदाहरणं यथा यादृशी अपि परिस्थितिः भवतु, क्रोधः नागच्छति। एवं अन्यानि उदाहरणानि। यादृशी अपि स्थितिः भवतु, परन्तु द्वेषः नास्ति, जलस् नास्ति, ईर्ष्या नास्ति। प्रसन्नः चेदपि अहं प्रसन्नः, अन्यः अप्रसन्नः चेदपि अहं प्रसन्नः एव। अप्रसन्नता तस्य अस्ति, मम नास्ति। अन्यस्य अप्रसन्नतायां
मयि अप्रसन्नतायाः प्रसारः कथं भवितुमर्हति? अर्थात मम तु समान स्थितिः अस्ति। एवं बहवः गुणाः सन्ति। हृदयेषु करुणा, हृदयेषु दया, हृदयेषु प्रीतिः, हृदयेषु श्रद्धा, हृदयेषु प्रेम, वृथा शंका नास्ति। अरे किं तस्मिन् विषये शंकायाः अपि विषयः नास्ति। एवं एते लघु लघु अंशाः अपि जीवने यथा यथा वर्धन्ते तथा अस्माकम् अन्तः शुद्धेः ग्राफ् वर्धते इति चिन्तनीयम्। सा एव शुद्धतायाः प्राकट्यम् अस्ति। एवं अन्तः शुद्धि, अन्तः शुद्धि विषये प्रश्नः एषः आसीत्। आत्मज्ञान विषये अपि प्रश्नः अस्ति। अहं स्त्री अस्मि इति भावना यावत् कालपर्यन्तम् अस्ति तावत् कालपर्यन्तम् आत्मज्ञानं नास्ति। पुरतः विद्यमानः पुरुषः अस्ति इति यावत् कालपर्यन्तं भावना अस्ति तावत् कालपर्यन्तम् आत्मज्ञानं नास्ति। हाँ, पुरतः विद्यमानं चैतन्यमात्रमेव अस्ति, परन्तु चैतन्यं सोपाधिकं पुरुषत्वेन इति स्पष्टभावना अस्ति चेत् समस्या नास्ति। तदा सः पुरुषः गोरः वा, कृष्णः वा, ब्राह्मणः वा, क्षत्रियः वा समस्या नास्ति। अतः भगवद्गीतायाम् उच्यते खलु, शुनि चैव स्वपाके च ब्राह्मण तत्त्वदर्शिनः इति उच्यते खलु। शुनि अर्थात शुनकः, डॉग वा, स्वपाकः चाण्डालः वा, अर्थात निकृष्ट कर्म कर्ता यः कोऽपि भवतु, सर्वत्र समान स्थितिः अस्ति। स्त्री वा, पुरुषो वा, किमपि अस्ति, बालः वा, वृद्धः वा, सर्वत्र एक समान चैतन्य घन परमात्मनः एव दर्शनम् अस्ति चेत् नास्ति, तदा एव सा स्थितिः आत्मस्थितिः भवति। एषा स्थितिः आगता चेत् विद्वान् अस्ति चेत् सर्वं त्यजति, विद्वत्सन्न्यासः। विद्वान् अस्ति चेत् सर्वं त्यजति एव, परन्तु तदानीं यदि एवं वस्त्रं धरति, गैरिकवस्त्रं, सः विद्वत्सन्न्यासी अस्ति। तदनास्ति इतोपि पुंत्व स्त्रीत्व इत्यादि भावना सन्ति जगतः पदार्थेषु। अनन्तरं तस्यापि रोदनम् आगच्छति, कदाचित् सुखं पदार्थेषु दृश्यते, प्रयत्नरतः अस्ति, परन्तु सामान्य मनुष्याणां यथा प्रयासः तथा नास्ति। तदानीं सः अध्यात्मयात्रायां यदि सन्यासं स्वीकरोति तदा विविदिशा सन्यासः, वेत्तुमिच्छा विविदिशा, आत्मानं वेत्तुम् इच्छति, तदर्थं सर्वं त्यक्तवान्, विविदिशा सन्यासः। कृपया सर्वे स्वयं परिचयं कुर्वन्ति वा? अद्य निमेषद्वय स्वीकृत्य स्वनाम सह परिचयः भवति चेत् उत्तमम्। चित्रे आगच्छतु, चित्रे आगच्छन्तु, अनन्तरं स्वनाम वदतु। बालिके आरम्भं करोतु। मम नाम अमृतश्री, गृहे अमृतश्री। अहं भारतदेशं मंगलवासरे आगच्छामि। ओ, तर्हि भवती हिमालयमपि आगच्छतु, स्वागतमस्ति। वयं केरलदेशे उत्तरकाशीम् आगच्छतु। उत्तरकाशीमपि आगच्छतु। इदानीं कुत्र अस्ति? इदानीं साक्रामेण्टो नगरे वसामि। केरलम् आगच्छति वा? आम्, अत्र आगच्छतु। स्वामीजी, केरले कुत्र आगच्छति? इडपल्लि, कोच्चि। मम गृहं समीपे अस्ति, आगच्छतु। त्रिशूरे। निश्चयेन। कति दिनानि भवन्ति? भारते एव अस्मि इदानीं। ओ अस्तु, निश्चयेन आगमिष्यामि। नन्दकुमार महोदयमपि
सः अपि आहूतवान्, सः तत्र निश्चयेन आगमिष्यति। मम नाम रेखा। रेखा अन्ये अपि परिचयं कुर्वन्तु कृपया। नमस्ते स्वामी, मम नाम स्नेहल। नमस्ते स्वामीजी, मम नाम जिगरः। वयं भवती एकवारं तत् कानिचन वाक्यानि लिखित्वा पीपीटी प्रेषितवती आसीत् किल? सम्यक्, उत्तमं। भवत्याः सम्यक् अभ्यासः अस्ति। भवती तथा सम्यक् अभ्यासं करोतु। समीचीनं। कुत्र अस्ति यदा कदापि प्रश्नाः अस्ति चेत् प्रष्टुं शक्यते। वयं कुत्र अस्ति कैलिफोर्निया राज्ये सेंटा क्लारा नगरे वसामि। समीचीनं। यदा गुजरातम् आगच्छति तदा आगच्छतु। उत्तरकाशीं, हिमालयम्। अन्ये अपि